अस्तु, अग्रे सराम। 10.1 मध्ये विशेषणशब्दाः सन्ति। शीघ्रं मन्दम् उच्चैः शनैः कथम् इति प्रश्नः भवति। अश्वः कथं चलति, शीघ्रं चलति अथवा मन्दं चलति, एवं प्रयोगः। अग्रे किमर्थम् इति प्रश्नः। सः किमर्थं विद्यालयं गच्छति, सः पठनार्थं विद्यालयं गच्छति। उत्तररूपेण यदा वयं वदामः तदा अर्थम् इति योजयामः। किमर्थं, समथिंग अर्थम्, एवं पठनार्थं, पाठनार्थं, निद्रार्थम्, एवं। 11.1 अत्र भूतकालरूपाणि दृश्यन्ते, बहवः सन्ति, बहूनि सन्ति, अतः एकनिमेषः अत्र स्थगयामः। प्रश्नाः सन्ति वा? भवन्तः समापितवन्तः किल एतत् कोष्टकं? पूर्वं समापितवन्तः? आं महोदय। अस्तु अस्तु, अग्रे सराम। 11.2 अत्र पुनः भूतकालरूपाणि दृश्यन्ते, अस्ति, सन्ति। अत्र एकवचने बहुवचने भवान् अस्ति, भवन्तः सन्ति, अहम् अस्मि, वयं स्मः। तत्तु वर्तमानकाले। भूतकाले तथैव भवान् आसीत्, भवन्तः आसन्, अहम् आसम्, वयम् आस्म इति। अस्तु, अग्रे सराम। भविष्यत्कालरूपाणि सन्ति 12.1 मध्ये। गमिष्यति, द्रक्ष्यति, करिष्यति, एवं रूपाणि सन्ति। 13.1 संबोधनरूपाणि दृश्यन्ते। रामः, राम इति भवति। कृष्णः, कृष्ण इति भवति। महोदयः, महोदय इति भवति। तथैव महोदया इति अस्ति किल स्त्रीलिङ्गरूपं, तत् कथं भवति? महोदये। महोदये। उत्तमं। तथैव सीता, सीते, आकारान्त स्त्रीलिङ्गशब्दाः एकारान्ते एंड कुर्वन्ति तत्र संबोधनरूपे। सीता इति आकारान्तपदम्, अतः सीते इति भवति। रमा, रमे, मान्या, मान्ये। परन्तु ईकारान्त स्त्रीलिङ्गशब्दाः ह्रस्व ईकारान्ते एंड कुर्वन्ति। भगिनी, भगिनी इति ह्रस्व इकारान्तः दृश्यते तत्र। अवगतं वा संबोधनरूपं? गौरी, गौरी। आम्, अत्र तत्र श्लोकः अस्ति किल, सरस्वती नमस्तुभ्यं वरदे कामरूपिणी। अत्र ह्रस्व इकारः सरस्वती, दीर्घं नास्ति। सरस्वती, हे सरस्वती नमस्तुभ्यं, एवं संबोधनरूपम् अस्ति। महोदय, ममापि एकः प्रश्नः अस्ति। आर्या इति स्त्रीलिङ्गरूपं खलु? आम्। आर्या, आर्ये। आम्। सम्पूर्ण पुंलिङ्गरूपं किं भवति? आर्यः वा? आर्यः। आम्। आर्यः। तत् सम्बोधनम्? आर्य। आर्य। आर्यः, आर्य भवति। आम्। अस्तु, धन्यवादः। अस्तु, अत्र प्रश्नाः सन्ति वा तावत्पर्यन्तम्? अस्तु, अग्रे सराम तर्हि। यदि तर्हि नूतनपाठः अस्ति। अत्र उदाहरणं पश्यामः। विद्युत् अस्ति, दीपः ज्वलति। यदि विद्युत् अस्ति तर्हि दीपः ज्वलति। यदि शालां गच्छामि तर्हि पाठं पठामि। अवगतं वा? यदि तर्हि। अस्तु, प्रथमप्रश्नं कोऽपि वदतु।
मल्लिकार्जुन महोदय, भवान् वदति वा? उत्तरं वदतु। उत्तरं हा। यदि पर्जन्यः अस्ति तर्हि वर्षम् अत्र अस्ति। ओ भिन्नम् अस्ति, तत्र स्नानं न ओ करोति इति। स्नानं न हा हा यदि स्नानं न करोति हा तर्हि शरीरं मलिनं भवति। आम्, उत्तमम्। तत्र राधा महोदय अग्रिमं करोति वा? महोदय, अहं कार्याने अस्मि, पुस्तकं ओ, नास्ति मम समीपे। अस्तु अस्तु, चिन्ता मास्तु। किञ्चित् समयानन्तरम् अहं गृहं गच्छामि। हा, अस्तु अस्तु। कृष्णाञ्जलि महोदय, भवती वदति वा? कार्यालयस्य विरामः अस्ति, चलनचित्रं पश्यामि। यदि कार्यालयस्य विरामः अस्ति तर्हि चलनचित्रं पश्यामि। आम्। कृष्णार्जुन महोदय। यदि आत्मविश्वासः अस्ति तर्हि सर्वं सुलभं भवति। उत्तमं। पुनः मल्लिकार्जुन महोदय, अग्रिमम्। यदि सर्वे सत्यकार्यं कुर्वन्ति तर्हि देशस्य उन्नतिः भवति। सत्कार्यं कुर्वन्ति। सत्कार्यं कुर्वन्ति आम् तर्हि देशस्य उन्नतिः भवति। आम्। कृष्णार्जुनी महोदय। अग्रिमं करोतु कृपया। कृष्णाञ्जलि महोदय, सॉरी। यदि मूल्यं न्यूनम् अस्ति तर्हि फलानि क्रीणामि। अत्र न्यूनम् इति नपुंसकलिङ्गे अस्ति। किमर्थम्? न्यूनम् इस् लेस्. If the cost is less, then I'll buy fruits. आम् सत्यं, परन्तु न्यूनम् इति नपुंसकलिङ्गे अस्ति पदं। किमर्थं नपुंसकलिङ्गे अस्ति? न्यूनः इति किमर्थं नास्ति? मूल्यं अपि नपुंसकलिङ्गम् अस्ति। मूल्यं नपुंसकलिङ्गे अस्ति, अतः न्यूनम् इति विशेषणम् अस्ति। विशेषणं सर्वदा विशेष्यस्य लिङ्गम् अनुसरति। मूल्यं नपुंसकलिङ्गे अस्ति, अतः न्यूनम् अपि नपुंसकलिङ्गे एव अस्ति। अस्तु, अग्रिमं कृष्णार्जुन महोदय। भवती विपणिं गच्छति, अहमपि आगच्छामि। यदि भवती विपणं गच्छति तर्हि अहम् अपि आगच्छामि। उत्तमं। मल्लिकार्जुन महोदय। यदि भवान् न पठति तर्हि परीक्षायाम् उत्तीर्णः न भवति। उत्तमं। कृष्णाञ्जलि महोदय। तर्हि कथं पाठं करोमि? कृष्णार्जुन महोदय। यदि लोकयानं वेगेन नागच्छति तर्हि समये तत्र न प्राप्नुमः। अवगतं वा? प्राप्नुमः कीदृशं रूपम्? अत्र नामपदं किं? बहुवचनं। तत्र नामपदं किं? न श्रूयते महोदय। प्राप्नुमः उत्तमपुरुष बहुवचनम्। आम्, उत्तमपुरुष बहुवचनं। तत्र नामपदं किं तर्हि? प्राप्नोति? न न न, अत्र गच्छन्ति इति वदामः। रामः इति शब्दः किल? रामाः गच्छन्ति बहुवचने। अत्र प्राप्नुमः इति अस्ति। अत्र सब्जेक्ट् किं? वयम्। आम्, अत्र उत्तमपुरुषे एकवचने कथम् अस्ति? अहं तत्र न प्राप्नोति। प्राप्नोमि। प्राप्नोमि। आम्, उत्तमम्। अस्तु, अग्रिमपाठं पश्यामः। 15.1 इति। च एव इति अपि।
सम्भाषणमस्ति। मल्लिकार्जुन महोदय पठति वा? भोः मित्र कुत्र गच्छति भवान्? अग्रिममपि पठतु। प्रवासार्थं गच्छामि। के गच्छन्ति? अहं, श्रीनिधिः, भास्करः, विमला च गच्छामः। मेखला अपि आगच्छामि इति उक्तवती। सा आगच्छति वा न वा इति न जानामि। अग्रिमं पठामि वा? अग्रे अपि पठतु। सा न आगच्छति एव। भवान् कथं जानाति? कथं जानाति? कथं जानाति इति। अत्र प्रथमं पश्यन्तु। अहं, श्रीनिधिः, भास्करः, विमला च गच्छामः। अन्ते भवति च इति। अहं, माता, पिता च प्रवासं गच्छामः। रामः, सीता, लक्ष्मणः च वनं गच्छन्ति। च इति अन्ते भवति। अस्तु वा? एकैकं वाक्यं वदन्तु च इत्यस्य उपयोगं कृत्वा। प्रथमं कः वदति वा का वदति? अहं वदामि महोदय। हा। अहं मम पुत्रम् आर्यपुत्रेण सह गच्छामि। सारी, अहं मम पुत्रम् आर्यपुत्रेण च गच्छामि। अहं मम पुत्रः इति वा? किं वक्तुमिच्छति? अहं न अवगतवान्। पुत्रेण, अहं मम पुत्रेण मम आर्यपुत्रेण सह च गच्छामि। सम्यक् वा? न, तत्र पुत्रेण तत्र जनत्रयम् अस्ति वा भवत्याः वाक्ये? पुत्रः अस्ति, मम पुत्रः अस्ति, आर्यपुत्रः अस्ति। अस्तु। अहं मम पुत्रः च आर्यपुत्रेण सह गच्छामि। अवगतं वा? न महोदय, ब्रेक् अभवत्। अहं न श्रुतवती। अत्र अहं मम पुत्रः च आर्यपुत्रेण सह गच्छामः। आर्यपुत्रेण सह पुनः वदतु महोदय। अहं मम पुत्रः च, अस्तु वा? अनन्तरम् आर्यपुत्रेण सह गच्छावः। अत्र जनद्वयमस्ति, गच्छावः। अवगतं वा? अत्र अहं कर्तृपदं नास्ति वा? अहं मम पुत्रः च तत्र पुरुषद्वयमस्ति, अतः द्विवचनं भवति। तत्र आर्यपुत्रेण सह इति वदामः किल? तत्र तृतीया विभक्तिः अस्ति। आर्यपुत्रः सब्जेक्ट् नास्ति, कर्तृपदं नास्ति। आर्यपुत्रः। आम्, सत्यम्। अहं मम पुत्रः कर्तृपदं, तत्र जनद्वयमस्ति, अतः द्विवचनं भवति क्रियापदम्। अहं मम पुत्रः च गच्छावः इति भवति। अत्र च मध्यमे आगच्छति, अन्ते न आगच्छति। यतोहि आर्यपुत्रः इत्यत्र कर्तृपदं समाप्तम्। अहं मम पुत्रः च इत्यत्र कर्तृपदं समाप्तम्। आर्यपुत्रेण सह इति भिन्नम् अस्ति, यूनिट् भिन्नम् अस्ति। तेन यदा तृतीया विभक्तिः भवति तत् कर्तृपदं भवितुं नार्हति। प्रथमा विभक्तौ यदस्ति तत् कर्तृपदम्। आमां, तत् जानामि। सो कर्तृपदम् एव प्रधानं, तत्रैव च आगच्छति। आम्, तद्दृष्ट्वा वचनं निर्णीयते। कर्तृपदम् एकवचने अस्ति चेत् तर्हि क्रियापदमपि एकवचने स्यात्। तत् जानामि, परन्तु अहं च कुत्र आगच्छति? कर्तृपदम् अनन्तरमेव आगच्छति। तृतीया विभक्ति अस्ति मम वाक्ये, परन्तु कर्तृपदम् अनन्तरं च आगच्छति। आम्, ओके, सम्यक् महोदय, धन्यवादः।
translate that sentence to English, would that translate to uh, my son and I are going with my husband? Yes. If instead of saying that way, if we have to say we all three are going, how do we हा say? हा Then भवती एव instead of प्रयत्नं Aryaputrena, we'll say Aryaputraha Gacchamaha. I mean, at the end we'll have cha also, यस् but it will be Gacchamaha. आम् गच्छामः So it means like we all three are going, आम् but we are taking out the names individually. आम् अहं मम पुत्रः आर्यपुत्रश्च सोरि तत्र सन्धिं कृतवान् अहं मम पुत्रः आर्यपुत्रः च गच्छामः Gacchamaha. हा अस्तु वा भवती वाक्यं वदतु महोदय Yeah, I हा wanted to say that sentence what she said, but ओ I was क्षम्यताम् busy in the first one, first Pratama Vibhakti. हा I'll come up with another sentence. Give me some time. अस्तु अस्तु कृष्णार्जुनमहोदय भवान् वदतु मम समीपे दूरवाणी लेखनी अङ्कनी च सन्ति सन्ति उत्तमं मल्लिकार्जुनमहोदय रामः रामः सीता लक्ष्मणः च वनं गतवन्तः। उत्तमम् आम् तर्जनी महोदय भवती वक्तुं शक्यते वा आं महोदय रामः लक्ष्मणः च वनं अत्र जनत्रयं भवतु Yeah. जनद्वयं मास्तु हा रामः लक्ष्मणः रामः लक्ष्मणः सीतायाः सह वने गतवन्तः। तत्र सीतायाः सह इति किमर्थम् सः समीपे तृतीया विभक्ति परन्तु तृतीया विभक्ति नास्ति सीतायाः हा किम् अस्ति तृतीया विभक्तिः सीता शब्दस्य I know लक्ष्मणस्य सह हा परन्तु षष्ठी विभक्ति अस्ति लक्ष्मणस्य लक्ष्मणेन सह हा परन्तु सीता इति स्त्रीलिङ्गशब्दः तृतीया विभक्तिः का स्त्रीलिङ्गशब्दस्य अहं न जानामि सीतया ओके सीतया सह हा परन्तु तत्र सीतया सह इति मास्तु यतोहि जनद्वयमेव भवति तत्र रामः लक्ष्मणः सीतया सह अपि च किञ्चित् कन्फ्यूषन् अस्ति अतः प्रथमा विभक्तिः भवतु रामः लक्ष्मणः सीता एवं वदतु पुनः वाक्यं वदतु रामः लक्ष्मणः सीता सह सीता च वनं गतवन्तः उत्तमम् उत्तमं च इति सर्वदा अन्ते भवति अस्तु कृष्णाञ्जनी महोदय वदति वा कन्दुकं चेस् क्रीडः च क्रीडति किं न श्रुतवान् पुनः वदतु मम पुत्रः कन्दुकं चेस् क्रीडः च क्रीडति चेस् क्रीडां च क्रीडति उत्तमम् सर्वे उक्तवन्तः वा अस्तु इति प्रयोगः अत्र पश्यन्तु सा आगच्छति वा न वा इति न जानामि सा आगच्छति वा न वा इति न जानामि आङ्ग्लभाषायां वयं कोट् इति कुर्मः किल यदा कदापि वयं कोट् कुर्मः तदा इति प्रयोगं कुर्मः संस्कृतभाषायाम् अत्र सा किम् उक्तवती इति न स्मरामि गोविन्दमहोदय किम् उक्तवान् इति न स्मरामि अवगतं वा अस्तु एकैकं वाक्यं वदन्तु इति
उपयुज्य। अहं सीतामातां दृष्टवान् इति हनुमान् उक्तवान्। अत्र माता इति शब्दः मास्तु, यतोपि किञ्चित् भिन्नम् अस्ति। हम्म। सीता भगिनी इति। सीता मातुः दृष्टवान् सम्यक् वा? मातुः न, मातरम् न इति भवति। मातरं अत्र द्वितीया विभक्ति। महोदय, महोदया इति भवतु, सीता महोदया। अहं सीतामहोदयं दृष्टवान् इति हनुमान् उक्तवान्। आम्, सीता महोदयां दृष्टवान् इति हनुमान् उक्तवान्। उत्तमम्। अग्रे मल्लिकार्जुन महोदय। भवान् किं खादति इति मम पुत्र पृच्छति। पुत्रः पृच्छति। आम्, उत्तमम्। कृष्णाञ्जनी महोदय। अहं दूरदर्शनं द्रष्टुम् इति मम पुत्रः वदति। द्रष्टुं तत्र सः द्रष्टुम् इच्छति। My son said I will watch TV. ओके, पश्यति किल? अहं पुनः वदतु वाक्यम्। अहं दूरदर्शनं पश्यति इति मम पुत्रः वदति। पश्यामि, अहं दूरदर्शनं पश्यति इति एवम् अहं स्थूलरूपम् उक्तवान्। पश्यामि इति उक्तवान्। उत्तमम्। कृष्णार्जुन महोदय। न श्रूयते महोदय, म्यूट् मध्ये अस्ति। गोविन्दमहोदयः किमर्थं कक्षां नागतवान् इति अहं न जानामि। उत्तमम्। तर्जनी महोदय। अहं चॉकलेहः खादितुम् इच्छामि इति मम पुत्रः वदति। चाकलेहं खादितुं, तत्र द्वितीया विभक्तिः अस्ति। उत्तमम्। पुनः वदतु महोदय वाक्यम्। अहं चॉकलेहं खादितुम् इच्छामि इति मम पुत्रः वदति। वदति। उत्तमम्। अस्तु। एकः विशेषं वदामि। सर्वाणि श्लोकानि अन्ते इति शब्द बहवः आगच्छति। इति श्रीमद्रामायणे इति आमाम्, राइट, सत्यम्। अस्तु, अपि इति अन्तिमम् अस्ति। तत्र कुत्र वर्तते अपि? मेखला अपि आगच्छामि इति उक्तवती। अत्र कोऽपि जनः गच्छति, अहमेव गच्छामि इति वदामि, अनन्तरं सा अपि आगच्छति इति वदामि। अहं प्रवासार्थं गच्छामि, अहं केवलं गच्छामि, अनन्तरं सा किमपि वदति, सा अपि आगच्छति। अधुना अपि इत्यस्य अर्थः ज्ञायते वा? ज्ञातं वा? अस्तु, कृष्णाञ्जनी महोदय वदति वा वाक्यम्? अहं what do we call apple? किम्? सेवफलं। सेवफलं। अहं सेवफलं खादितुम् इच्छामि। जम्बीफलं, जम्बीफलं, जम्बीरं, जम्बीरमपि खादितुम् इच्छामि।
जम्बीरम् इस् लेमन्. लेमन् आम् राधा महोदय भवती एव वदतु अग्रिमवाक्यम् अहं पूरिकां लड्डुकम् अपि खादितुम् इच्छामि. उत्तमं मल्लिकार्जुन महोदय what do you call first आरंभे रामः एवं only एवं right रामः एव वनं गच्छति अनन्तरं सीता अपि गतवती गच्छामि इति उक्तवती गच्छामि इति उक्तवती आमाम् उत्तमं तर्जनी महोदय गच्छामि या गमिष्यामि गमिष्यामि द्वयमपि गमिष्यामि तत् सम्भाषणं तु अयोध्यायामेव प्रवृत्तम् अतः तर्जनी महोदय मम पुत्रः टाको बेल मध्ये बरिटो टाको अपि खादितुम् इच्छति उत्तमं कृष्णार्जुन महोदय न श्रूयते महोदय म्यूट् मध्ये अस्ति भवतः सह अहम् अपि आगच्छामि इति मम पुत्रं वदति मम पुत्रः वदति न अवगतं महोदय पुनः वदतु भवतः सह अहम् अपि आगच्छामि तृतीया विभक्तिः भवेत् सः इत्यस्य उपयोगः अस्ति किल तत्र भवान् इत्यस्य तृतीया विभक्तिः का भवान् इति प्रथमा विभक्तिः तृतीया विभक्तिः भवता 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 सह अग्रिमं वदतु भवता सह अहमपि आगच्छामि इति मम पुत्रः वदति उत्तमं भवता सह अत्र भवती अस्ति चेत् भवत्या सह अहमपि आगच्छामि एवं वाक्यं भवति भवता सह अत्र एव इत्यस्य प्रयोगं वयं विस्मृतवन्तः महोदय एकः प्रश्नः अस्ति how do we differentiate between cha and api in this sentence? Only difference is cha will come at the end and api will come in between. न तत्र अर्थव्यत्यासः वर्तते तत्र पश्यतु कथं वक्तव्यम् अहं मम मित्रं च अहं मम अनुजः अनुजा च प्रवासं गच्छामः किल अहं प्रवासं गच्छामि मम अनुजः अपि आगच्छति I think api means also and api we are generally splitting into two sentences but for cha it's like one sentence is it true or there could be a chance where everything can come in one sentence सामान्यतः अपि इति अग्रिमवाक्ये भवति यदा वयम् आल्सो इति प्रयोगं कुर्वन्ति किल तथैव यदि आल्सो इति एकवाक्ये एव भवितुम् अर्हति तत्र अपि भवितुम् अर्हति because I got a doubt when Radha Mohodaya said her sentence I didn't get the difference between the sentence which we saw here and her sentence were very similar. The only difference I noticed is instead of cha she used api, so I got confused. राधा महोदय किम् उक्तवती पुनः वदति वा
अहं पूरिकां लड्डुकम् अपि खादितुम् इच्छामि। ओ अत्र च इति भवितव्यं। क्षम्यताम्, च इति भवितव्यम्। अहं पूरिकां खादितुम् इच्छामि, लड्डुकमपि खादामि, लड्डुकमपि खादितुम् इच्छामि। हा किल? सम्यक्। उत्तमः विचारः। गुड् अब्सर्वेशन् भगिनी। अस्तु, अत्र एव इति अस्ति किल प्रयोगः। अहम् एव गच्छामि इति एवं वाक्यमस्ति। अहं गच्छामि एव, अत्र व्यत्यासः कः इति जानन्ति वा? अहमेव मीन्स् ऐ ओन्ली। तत्र आङ्ग्लभाषायां मास्तु। अहमेव गच्छामि, कोऽपि न आगच्छति मम मया सह। अनन्तरं अहं गच्छामि एव। निश्चयरूपेण गच्छामि। किम् उक्तवान्? निश्चितरूपेण निश्चयेन गच्छामि। भवान् आगच्छति वा इति कोऽपि पृच्छति। भवान् किमपि कार्यक्रमः प्रवर्तते, भवान् आगच्छति वा इति पृच्छति। अहं गच्छामि एव, अहम् आगच्छामि एव इति वदामि। निश्चयेन आगच्छामि इति अर्थः। यत्र अवधारणमस्ति, एम्फसिस् भिन्नमस्ति। अहम् एव आगच्छामि इत्युक्ते अहं केवलम् आगच्छामि, अन्यः कोऽपि न आगच्छति। अहं गच्छामि एव इति वदामि चेत् अहं निश्चयेन गच्छामि। गच्छामि इत्यस्य उपरि अवधारणम्, एम्फसिस् अस्ति तत्र। अवगतं वा? अस्तु, एकैकं वाक्यं वदन्तु एवम् एव इति उपयुज्य। मल्लिकार्जुन महोदय। एकः श्लोकम् अस्ति वा? पूर्णमेव अवशिष्यते, पूर्णमिदं पूर्णमदः पूर्णम् एव अवशिष्यते। पूर्णम् एव उत्तमं। स्मरामि। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णमस्य पूर्णमादाय पूर्णमेव अवशिष्यते। पूर्णमेव अवशिष्यते। पूर्णम् एव अवशिष्यते। उत्तमं। कृष्णार्जुन महोदय। अहमेव गीतं गायामि। उत्तमं। गायामि। उत्तमं। राधा महोदय। क्षम्यताम्, I'll have to take care of something. अस्तु वा? अस्तु अस्तु। राधा महोदय। अहमेव जुलै मासे भारतं गच्छामि। उत्तमं। कृष्णाञ्जनी महोदय। अहं चाय पानकं कॉफी पानकं न पिबामि, अहं दुग्धम् एव पिबामि। उत्तमम्। अहमपि। अत्र वाक्ये पश्यन्तु, सा न आगच्छति एव इति अस्ति। पाठे 15.1 मध्ये सा न आगच्छति एव इत्युक्ते सा निश्चयेन न आगच्छति इति अर्थः। अस्तु, अवगतं वा? आं महोदय। अस्तु, अग्रिमपाठं पश्यामः। तर्हि 16.1 तः अपि च पर्यन्तम्। अत्र नारायणः 6:00 7:00 योगासनं करोति। तत् स्केड्यूल् दत्तमस्ति, शीघ्रं कुर्मः। तत्र कृष्णार्जुनमहोदय अग्रिमं करोति वा? नारायणः 6:00 7:00 योगासनं करोति। अग्रिमम् अपि वदतु। नारायणः सपाद
सप्तवादनतः सपाद अष्टवादनपर्यन्तं गृहपाठं पठति। उत्तमं। राधा महोदय? दशवादनतः पञ्चवादनपर्यन्तं सः विद्यालयं गच्छति। मल्लिकार्जुन महोदय? नारायणस्य 5 6 क्रीडति। क्रीडां करोति, क्रीडति। नारायणस्य इति नास्ति, नारायणः। नारायणः। कृष्णाञ्जलि महोदय? म्यूट् मध्ये अस्ति वा? सपाद षड्वादनतः सपाद सप्तवादनपर्यन्तं सार्ध सप्तवादनपर्यन्तम् अध्ययनं करोति। उत्तमम्। अन्तिमं कृष्णार्जुन महोदय? नारायणः दशवादनतः पञ्चवादनपर्यन्तं निद्रां करोति। उत्तमम्। अस्तु, 16.1 अपि तदेव अस्ति, अतः वयं तत् स्किप् कुर्मः। एकैकं वाक्यं वदन्तु, तः पर्यन्तम् इति उपयुज्य। कृष्णार्जुन महोदय? अहं जनवरी मासतः जनवरी मासतः फेब्रुवरी मासपर्यन्तं भारतं गच्छामि। उत्तमं। तर्जनी महोदय? अहं सोमवासरतः शुक्रवासरपर्यन्तं कार्यं करोमि। उत्तमं। मल्लिकार्जुन महोदय? अहम् 8 सपाद 9 संस्कृतकक्षायाम् उपविशामि। कृष्णाञ्जलि महोदय? महोदय न श्रूयते। अहं शुक्रवासरतः रविवासरपर्यन्तं जॉर्जिया स्टेट यूनिवर्सिटी कलाशालां गच्छामि। उत्तमम्। अस्तु, अग्रिमपाठं पश्यामः। आरभ्य इति प्रयोगः दृश्यते। अत्र माला इति कृष्णाञ्जलि महोदय भवतु, गोपालः इति कृष्णार्जुन महोदय भवतु। क्रमशः पठन्तु सम्भाषणं। गोपाल, भवतः परीक्षा समीपम् आगता अस्ति। अग्रिमम् अत्र अद्य आरभ्य। You want me to continue all? I thought someone else is taking मालायाः एव अस्ति तत्। अद्य आरभ्य प्रतिदिनं पठतु। उत्तमं। कृष्णार्जुन महोदय? अद्य अहं मित्रस्य गृहं गच्छामि। श्वः आरभ्य पठिष्यामि भगिनी। अत्र पश्यन्तु, भगिनी इति सम्बोधनरूपे अस्ति। ह्रस्व इकारः भगिनी। उत्तमम्। अग्रे भवतु गोपाल, विद्यालये योगासनकक्ष्या कदा आरभ्य भविष्यति? परश्वः आरभ्य भविष्यति। परश्वः मम अवकाशः न भविष्यति। परश्वः आरभ्य अहमपि योगासनकक्ष्याम् आगमिष्यामि। भगिनी, मातुलस्य पत्रम् आगतं वा?
नैव भोः अहं परह्यः आरभ्य तस्य प्रतीक्षां कृतवती परन्तु न आगतम् एव। उत्तमम्। आरभ्य इति प्रयोगः अद्य आरभ्य, ह्यः आरभ्य, परह्यः आरभ्य एवं प्रयोगाः सन्ति। यदि भवन्तः शब्दम् उपयुज्य वक्तुम् इच्छन्ति तर्हि मङ्गलवासरात् आरभ्य अहं किमपि कृतवान्, पञ्चमी विभक्तिः उपयुज्यते। आरभ्य इति यदा भवति तदा पञ्चमी विभक्तिः उपयुज्यते। अहं सोमवासरात् आरभ्य कार्यं करोमि। अवगतं वा? न महोदय। आरभ्य इति शब्दः अवगम्यते वा? अत्र पाठे प्रश्नाः सन्ति वा? अद्य आरभ्य प्रतिदिनं पठतु इति वदति, श्वः आरभ्य पठिष्यामि इति वदति सः पुत्रः। स्पष्टं वा? न श्रूयते महोदय। स्पष्टं, बट पंचमी विभक्ति न अत्र अवगतम्। अत्र पञ्चमी विभक्तिः नास्ति, यतोहि अत्र सर्वे शब्दाः अव्ययानि, सर्वाणि अपि अव्ययानि, अद्य, श्वः, कदा अव्ययानि सन्ति, अतः विभक्तयः न सन्ति। परन्तु यदि विभक्तयः सन्ति, मङ्गलवासरः, सोमवासरः, अत्र विभक्तयः सन्ति किल, तदा पञ्चमी विभक्तिः उपयुज्यते। फ्रॉम मंडे आई स्टार्टेड, स्टार्टिंग मंडे, सोमवासरतः कार्यं करोमि एवम्, अथवा सोमवासरात् कार्यं करोमि। अवगतं वा? अस्तु। अत्र अन्यः प्रश्नः अस्ति वा अस्मिन् पाठे? आरभ्य, अद्य आरभ्य इति। नैव भोः इति वदति अन्ते माला। नैव इति इत्यस्य अर्थः किम्? न एव। न एव। अत्र सन्धिः अस्ति, अतः नैव इति भवति, परन्तु न एव इति पदद्वयम्। अस्तु, अवगतं वा? अस्तु, एकः प्रश्नः अस्ति। हा। यदि सोमवासरात् उपयुज्ये तर्हि आरभ्यः अपि वक्तुं वा न वा? सोमवासरात् आरभ्य आरभ्य इत्येव, सोमवासरात् आरभ्य कार्यं करोमि। द्वयोरपि So द्वयो both be redundant there. use both. Soomavasarat arabhya. So किम्? isn't it redundant? Like is it? किञ्चित् तत्र आरभ्य इति न आवश्यकं। सोमवासरात् कार्यं करोमि इत्यपि वक्तुं शक्यते, परन्तु स्पष्टीकरणाय यदि आरभ्य इति वक्तव्यमेव तर्हि सोमवासरात् आरभ्य इति वक्तुं शक्यते। अस्तु महोदय। एकैकं वाक्यं वदन्तु कृष्णाञ्जनी महोदय। न श्रूयते महोदय। अहं सोमवासरात् योगासनम् आरभ्य करिष्यामि। आरभ्य इति पञ्चमी विभक्त्यानन्तरम् एव भवतु। सोमवासरात् आरभ्य एवं यूनिट् अस्ति तत्। भवती आरभ्य इति अनन्तरम् उक्तवती किल भवत्याः वाक्ये। पुनः वदतु वाक्यम्। अहं सोमवासरात् योगासनम् आरभ्य करिष्यामि। आरम्भं करिष्यामि। एवं ओके ओके। योगासनम् आरभ्य इत्यपि वक्तुं शक्यते, परन्तु अर्थः भिन्नः तत्र। योगासनम् आरभ्य करोति इति अर्थः भवति तत्र। सोमवासरात् इति पञ्चमी विभक्तिः उपयुज्यते, परन्तु तत्र पञ्चमी
तेः लिङ्क् नास्ति। सोमवासरात् आरभ्य इति न भवति, योगासनम् आरभ्य इति भवति। I wanted to say I'll start yogasanam from Monday. हाँ, फ्रॉम मंडे, हाँ, तत्र सोमवासरात् आरभ्य इति वक्तव्यम्। यतोहि यत् पदं I didn't भवति, get the हाँ point you're trying to emphasize. हाँ, so depending on where you place arabhya, it where it links is different. So if you say arabhya right after somavasarat, then you get the meaning that beginning somavasara I will do something. But if you say yogasanam arabhya, then beginning yogasanam, the arabhya becomes linked to yogasanam. So how can you translate it into English, both the sentences? I didn't get the difference. Okay, so aham सोमवासरात् आरभ्य योगां करोमि। तो योगं करोमि, योगासनं करोमि, किल? बिगिनिंग मंडे आई विल डू योगा। अहं सोमवासरात् आरभ्य योगं करोमि। अवगतं वा? बिगिनिंग मंडे, स्टार्टिंग फ्रॉम मंडे, आई विल डू योगा। न श्रूयते महोदय। Asking, I didn't get which sentence is referring to which meaning. Huh, so this is the, okay, that's the meaning I'm telling you. So for this sentence, aham somavasarat arabhya yogasanam karomi. For this sentence, the meaning is beginning or starting from Monday, I will do yoga. Okay. Okay. Aham, let's leave the Panchami, because as Krishnarjuna Mahodaya said, the Panchami Bhakti and Arabhya are redundant. So you don't need Arabhya technically when you're using Panchami. This is, so if we just say aham yogasanam arabhya khadami, or kimapi, aham yogasanam arabhya kimapi karomi, then having begun yogasanam, I will do something. That becomes the meaning. So the sentence which I came up with, The sentence which you came up with was, okay, Somavasarat yogasanam arabhya, starting from Monday, having started doing yogasanam, kimapi karomi. Huh. I got a gist of it. I think I'll have to work a little more on that. Huh. But I got what you said. Okay, okay. Just, it's a technical thing. Just so you understand, wherever you use arabhya, the position of that word matters. Yeah, so whatever word comes before it is the word it applies to. So if you use it right after yogasanam, it will apply to yogasanam. If you use it right after somavasara, it will apply to that. Astu. Agre kah vadati va ka vadati? Vadatu. राधा भगिनी, ओके, धन्यवादः। आगामी बुधवासरात् आरभ्य अहं क्रूस् मध्ये प्रवासार्थं गमिष्यामि। उत्तमं। मल्लिकार्जुन महोदय। मार्च मासात् कालं परिवर्तनं भवति। कालपरिवर्तनं भवति। कालपरिवर्तनं भवति। हाँ, तत्र आरभ्य इति उपयुञ्ज्महे, यतोहि तस्यैव पाठः मार्च मासात् आरभ्य कालपरिवर्तनं भवति। उत्तमं। तर्जनी महोदय। अहं स्वः आरभ्य प्रतिदिनं संस्कृत अभ्यासं करोमि। उत्तमं। कृष्णार्जुन महोदय। Like Gopal. Okay. अहं परश्वः आरभ्य क्रिकेट् क्रीडां क्रिकेट् क्रीडामि। क्रीडा, उत्तमम्। अस्तु, अत्र कोऽपि प्रश्नः अस्ति वा अस्मिन् पाठे? गृहपाठरूपेण 10 वाक्यानि लिखन्तु
अत्र यानि कानि पदानि वयं पठितवन्तः यदि तर्हि च एव अपि तः पर्यन्तम् अपि च आरभ्य तानि सर्वाणि अपि उपयुज्य भिन्नभिन्नवाक्येषु दशवाक्यानि लिखन्तु एट्लीस्ट् दशवाक्यानि लिखन्तु अस्तु वा अस्तु महोदय। अस्तु तर्हि समापयामः एकः प्रश्नः शान्ति- अस्ति गोविन्दराज महोदय कदा आसीत् कदा सः अद्य आगच्छति। विमाने अस्ति प्रवासे अस्ति प्रायः अग्रिमसप्ताहे सः आगमिष्यति भारततः कुत्र गतवान् इति न जानामि अच्छा अच्छा अस्तु समापयामः शान्तिमन्त्रं वदति वा कोऽपि वा कापि राधा महोदय मल्लिकार्जुन महोदय वदतु राधा भगिनी go ahead if you know सर्वे भवन्तु सुखिनः वदामि भवान् एव वदतु महोदय। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः धन्यवादः शुभरात्रिः महोदय। शुभरात्रिः राम राम। राम राम मिलामः।